नमस्कार भक्तांनो आज तुम्ही हा मंत्र ऐकायला इथे आला आहात म्हणजेच तुमच्या आयुष्यात कुठेतरी आर्थिक अडचण अस्थिरता किंवा मनातील एक शांत इच्छा नक्कीच आहे आई महालक्ष्मी ही फक्त दहन देणारी नाही सुख शांती समाधान आणि स्थैर्य देणारी अधिशक्ती आहे डोळे हलकेच मिटा मन शांत करा आणि पूर्ण श्रद्धेने माझ्या सोबत मंत्र जपा मंत्र असा आहे ओम श्रीमहालक्ष्मीचे विदमहेनुरूपीन धीमही तन्नो लक्ष्मी प्रचोत्यात हा मंत्र केवळ शब्द नाही ही आई, आई लक्ष्मीला केलेली एक आर्ध आहे पूर्ण विश्वासाने जपा आणि चमत्कार अनुभवायला तयार व्हा आई महालक्ष्मीची कृपा ही फक्त पैशापुरती मर्यादित नसते ती आपल्या घरात समाधान प्रेम आणि स्थैर्य घेऊन येते खरे धन म्हणजे फक्त नोटा नाहीये तर मन शांती चांगले आरोग्य आणि कुटुंबातील आनंद आहे हा मंत्र श्रद्धेने जपा पण त्याचबरोबर प्रामाणिक परिश्रम चांगले विचार आणि कृतज्ञता सोडू नका लक्षात ठेवा जेथे विश्वास आणि सकारात्मकता असते तेथेच लक्ष्मीचा वास असतो चला तर मग मंत्राला सुरुवात करूया तत्पूर्वी तुम्ही चॅनलवरती नवीन असाल तर चॅनलला लाईक सबस्क्राईब केल्याशिवाय पुढे जाऊ नका ओम श्री महालक्ष्मी धनरूपेण धीमाही धनो लक्ष्मी प्रचोदयात ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीं महालक्ष्मी च विद्महे धनरूपेण धीमहि तन्नो लक्ष्मी प्रचोदयात्